कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। ओम नमो भगवते वासुदेवाय। श्रीमद्भगवद्गीता श्लोकहरू अतः चतुर्थ अध्याय दिव्यज्ञान। श्री भगवान् उवाच इमं विवस्वते योगं प्रोक्तवानहमव्ययं विवस्वान् मनवे प्राह मनुरिक्ष्वाकवे ब्रवीत्। एवं परंपरा प्राप्तमीमं राजर्षयो विदुः सकाले नेह महता योगो नष्टः परन्तप। स एवायं मया तेद्य योगः प्रोक्तः पुरातनः भक्तोऽसि मे सखा चेति रहस्यं ह्येतदुत्तमम्। अर्जुन उवाच अपरं भवतो जन्म परं जन्म विवस्वतः कथमेतद्विजानीयां त्वमादौ प्रोक्तवानिति। श्री भगवान् उवाच बहूनि मे व्यतीतानि जन्मानि तव चार्जुन तान्यहं वेद सर्वाणि न त्वं वेत्थ परन्तप। अजोऽपि सन्नव्ययात्मा भूतानामीश्वरोऽपि सन् प्रकृतिं स्वामधिष्ठाय सम्भवाम्यात्ममायया। यदा यदा हि धर्मस्य ग्लानिर्भवति भारत अभ्युत्थानं यधर्मस्य तदात्मानं सृजाम्यहम्। परित्राणाय साधूनां विनाशाय च दुष्कृतां धर्मसंस्थापनार्थाय सम्भवामि युगे युगे। जन्म कर्म च दिव्यमेवं यो वेत्ति तत्त्वतः त्यक्त्वा देहं पुनर्जन्म नैति मामेति स्वार्जुन। वीतरागभयक्रोधाः मन्मयः मामुपाश्रिताः बहवो ज्ञानतपसा पूता मद्भावमागताः। ये यथा मां प्रपद्यन्ते तांस्तथैव भजाम्यहं मम वर्तमानुवर्तन्ते मनुष्याः पार्थ सर्वशः। चातुर्वर्ण्यं मया सृष्टगुणकर्म विभागशः तस्य कर्तारमपि मां विद्यकर्तारमव्ययम्। न मां कर्माणि लिम्पन्ति न मे कर्मफले स्पृहः इति मां यभिजानाति कर्मभिर्न स बध्यते। एवं ज्ञात्वा कृतं कर्म पूर्वैरपि मुमुक्षुभिः कुरु कर्मैव तस्मात् त्वं पूर्वैः पूर्वतरं कृतम्। किं कर्म किमकर्मेति कवयोऽप्यत्र मोहिताः तते कर्म प्रवक्ष्यामि यज्ञात्वा मोक्ष्यसे शुवा। कर्मणो ह्यपि बोद्धव्यं च विकर्मणः अकर्मणश्च बोद्धव्यं गहना कर्मणो गतिः। कर्मण्य कर्मयः पश्येद् कर्मणि च कर्मयः स बुद्धिमान् मनुष्येषु स युक्तः कृत्स्नकर्मकृत्। यस्य सर्वे समारम्भाः कामसङ्कल्पवर्जिताः ज्ञानाग्निदग्धकर्माणं तमाहुः पण्डितां बुधाः। त्यक्त्वा कर्मफलासङ्गं नित्यतृप्तो निराश्रयः कर्मण्यभिप्रवृत्तोऽपि नैव किञ्चित् करोमि सः। निराशीर्यतचित्तमाः त्यक्तसर्वपरिग्रहः शरीरं केवलं कर्म कुर्वन्नाप्नोति किल्बिषम्। यदृच्छालाभसं तुष्टो द्वन्द्वातीतो विमत्सरः समसिद्धावसिद्धौ च कृत्वापि न निबध्यते। गतसङ्गस्य मुक्तस्य ज्ञानवस्थितचेतसः यज्ञायाचरतः कर्म समग्रं प्रविलीयते। ब्रह्मार्पणं ब्रह्म हविर्ब्रह्माग्नौ ब्रह्मणाहुतं ब्रह्मैमतेन गन्तव्यं ब्रह्मकर्म समाधिना। दैवमेवापरे यज्ञं योगिनः पयुर्पासते ब्रह्माग्नावापरे यज्ञं यज्ञेनैवोपजुह्वति। श्रोत्रादीनिन्द्रियाणि अन्ये संयमाग्नेषु जुह्वति शब्दादीन् विषयान्यन्ये इन्द्रियाग्नेषु जुह्वति। सर्वाणीन्द्रियकर्माणि प्राणकर्माणि चापरे आत्मसंयम्य योगानौ जुह्वति ज्ञानदीपते।
द्रव्ययज्ञास्तपोयज्ञा योगयज्ञास्तथा परे स्वाध्यायः ज्ञानयज्ञाश्च यतः संशीतव्रताः अपाने जुह्वति प्राणं प्राणे पानं तथा परे प्राणापानगतिः रुद्ध्वा प्राणायामपरायणाः अपरे निहताहार प्राणान् प्राणेषु जुह्वति सर्वेऽप्येतो यज्ञविदो यज्ञक्षपितकल्मषाः यज्ञशिष्टामृतभुजो यान्ति ब्रह्म सनातनम् न्यायं लोकोऽस्त्ययज्ञस्य कुतोऽन्यः कुरु शतम् एवं बहुविद्या यज्ञा वितता ब्रह्मणो मुखे कर्मजान् विद्धि तान् सर्वान् एवं ज्ञात्वा विमोक्ष्यसे श्रेयान् द्रव्यमयादज्ञाज्ञानयज्ञः परन्तप सर्वं कर्मखिलं पार्थ ज्ञाने परिसमाप्यते तद्विद्वि प्रणिपातेन परिप्रश्नेन सेवया उपदिक्ष्यन्ति ते ज्ञानं ज्ञाननस्तत्त्वदर्शिनः यज्ञात्वा न पुनर्मोहमेवं यस्यासि पाण्डवः येन भूतानि यशेषाणि द्रक्ष्यस्यात् मन्यथो मयि अपि चेदसि पापेभ्यः सर्वेभ्यः पापकृतं सर्वं ज्ञानप्लेनैव वृजिनं सन्तरिष्यासि यथैधांसि संविदोऽग्निर्भस्मसात् कुरुतेऽर्जुनः ज्ञानाग्निः सर्वकर्माणि भस्मसात् कुरुते तथा श्रद्धावान् लभते ज्ञानं तत्परः संयतेन्द्रियः ज्ञानं लब्ध्वा परा शान्तिर्मचिरेणाधिगच्छति अज्ञश्च श्रद्धानश्च संशयात्मा विनश्यति नायं लोकोऽस्ति न परो न सुखं संशयात्मनः योगसन्न्यस्तकर्मणं ज्ञानसंच्छिन्न संशयन् आत्मवन्तं न कर्मणि निबन्धन्ति धनञ्जय तस्माद् ज्ञानसम्भूतं हृष्ठं ज्ञानासीनात्मनः छित्त्वैनं संशयं योगमातिष्ठोत्तिष्ठ भारत। इस प्रकार श्रीमद् भगवद गीता ग्रंथ अंतर्गत दिव्य ज्ञान शीर्षक चतुर्थ अध्याय को भक्ति वेदांत तात्पर्य समाप्त भयो। धन्यवाद।